भूयासुर्भासयन्तो भुवनमभिनवा भानवो भानवीयाः भक्तिप्रह्वाय दातुम् मुकुलपुटकुटीकोटरक्रोडलीनाम् लक्ष्मीमाकृष्टुकामा इव कमलवनोद्घाटनम् कुर्वते ये कालाकारान्धकाराननवतित जगत्साध्वसध्वम् सकल्याः कल्याणम् वः क्रियासु किसलयरुचयस्ते करा भास्करस्य गर्भेष्वम्भोरुहाणाम् शिखरिषु च शिताग्रेषु तुल्यम् पतन्तः प्रारम्भे वासरस्य व्युपरति समये चैकरूपास्तथैव निष्पर्यायम् प्रवृत्तास्त्रिभुवन भवन प्राङ्गणे पान्तु युष्मान् ऊष्मानम् सन्तताध्वश्रमजमिव भृशम् बिभ्रतो ब्रध्नपादाः प्रभ्रश्यत्युत्तरीयत्विषितमसि समुद्वीक्ष्य वीतावृती प्राक् झन्तूम् स्तन्तून्यथा यानतनुवितनुते दिग्मरोचिर्मरीचीन् ते सान्द्रीभूय सद्यः क्रमविशददशाशादशाली विशालम् शश्वत्सम्पादयन्तोऽम्बरममलमलम् मङ्गलम् वो दिशन्तु न्यक्कुर्वन्नोषधीशे मुषितरुचिशुचे वौषधीः प्रोषिताभा भास्वद्ग्रावोद्गतेन प्रथममिव कृताभ्युद्गतिः पावकेन पक्षच्छेदव्रणाश्रुश्रुत इव दृशतो दर्शयन् प्रातरद्रेः आताम्रस्तीव्रभानोरणभिमतनुते साद्गभस्युद्गमो वः शीर्णघ्राणाङ्घ्रिपाणीन् व्रणिभिरवघणैर्गर्गराव्यक्तघोषान् दीर्घाघ्रातानघोगैः पुनरपि घटयत्येक उल्लाघयन्यः घर्मांशोस्तस्य वोऽन्तर्द्विगुणघनघृणा निघ्ननिर्विघ्नवृत्तेः दत्तार्घाः सिद्धसङ्घैर्विदधतु घृणयः शीघ्रमम्भो विघातम् बिभ्राणा वामनत्वम् प्रथममथ तथैवांशवः प्रांशवो वः क्रान्ताकाशान्तरालास्तदनु दश दिशः पूरयन्तस्ततोऽपि ध्वान्तादाच्छिद्य देवद्दिश इव बलितो विश्वमाश्वश्रुवाणाः कृच्छ्राण्युच्छ्राय हेलोपहसितहरयो हारिदश्वा हरन्तु उद्गाढेनारुणिम्ना विदधति बहुलम् येरुनस्यारुणत्वम् मूर्धोद्धूतौ खलीनक्षतरुधिररुचो ये रथाश्वाननेषु शैलानाम् शेखरत्वम् श्रितशिखरिशिखास्तन्वते ये दिशन्तु प्रेङ्खन्तः खेखरांशोः खचितदिनमुखास्ते मयूखाः सुखम् वः दत्तानन्दाः प्रजानाम् समुचितसमया कृष्टसृष्टैः पयोभिः पूर्वाह्ने विप्रकीर्णा दिशि दिशि विरमत्यन्नि संहारभाजः दीप्तांशोर्दीर्घदुःखप्रभव भवभयोदन्वदुत्तारणावः गावो वः पावनानाम् परमपरिमिताम् प्रीतिमुत्पादयन्तु बन्धध्वंसैकहेतुम् शिरसि नतिरसा बद्धसन्ध्याञ्जलीना लोकानाम् ये प्रबोधम् निदधति विपुलाम् भोजखण्डाशयेव युष्माकम् ते स्वचित्तप्रथितपृथुतर प्रार्थना कल्पवृक्षाः कल्पन्ताम् निर्विकल्पम् दिनकरकिरणाः केतवः कल्मषस्य धारारायोधनायापदि सपदि करालम्बभूताः प्रपाते तत्त्वालोकैकदीपास्त्रिदशपदि पुरप्रस्थितौ वीथ्य एव निर्वाणोद्योगि योगि प्रगमनिजतनुद्वारिवेत्रायमाणा त्रायन्ताम् तीव्रभानोर्दिवसमुखसुखा रश्मयः कल्मषाद्वः प्राचिप्रागाचरन्त्यो नतिचिरमचले चारुचूडामणित्वम् मुञ्चन्त्यो रोचनाम्बः प्रचुरमिव दिशामुच्चकैश्चर्चनाय चाटूत्कैश्चक्रनाम्नाम् चतुरमविचलैर्लोचनैरच्यमानाः श्रेष्ठन्ताम् चिन्तितानामुचितमचरमाश्चण्डरोचिरुचो वः एकम् ज्योतिर्दृशौ द्वे त्रिजगति गदितान्यब्जजास्यैश्चतुर्भिः भूतानाम् पञ्चमम् यान्यलमृदुषु तथा षट्सु नानाविधानि युष्माकम् तानि सप्त त्रिदश मुनिनुतान्यष्टदिग्भाञ्जिभानोः यान्ति प्राण्येन वत्वम् दश दधतु शिवम् दीधितीनाम् शतानि आवृत्तिभ्रान्त विश्वाश्रममिव दधतः शोषिनः श्वोष्मनेव ग्रीष्मे दावाग्नितप्ता इव रसमसकृत्येधरित्र्याधयन्ति ते प्रावृष्यात्तपानादिशयरुज इवोद्वान्ततो यागिमर्तौ मार्तण्डस्या प्रचण्डाश्चिरमशुभभिदे भीषवो वो भवन्तु तन्वाना दिग्वधूनाम् समधिकमधुरा लोकरम्यामवस्थाम् आरूढ प्रौढिलेशोत्कलितकपिलिमालङ्कृतिः केवलैव उज्जृम्भाम् भोजनेत्र द्युतिनिदिनमुखे किञ्चिदुद्भिद्यमाना
श्मश्रुश्रेणीव भासाम् दिशतु दशशती शर्म घर्मत्विषो वः मौळीन्दोर्मैषमोषीद्युतिमिति वृषभाङ्गेन यः शङ्गिनेव प्रत्यग्रोद्घाटिताम्भोरुहगुहरगुहा सुस्थितेनेव धात्रा कृष्णेन ध्वान्तकृष्णस्वतनुपरिभवत्रस्नुनेव स्तुतोलम् त्राणायस्तात्तनीयानपिति विररिपोः सत्विषामुद्गमो वः विस्तीर्णम् व्योमदीर्घा सपदि दश दिशो व्यस्तवेलाम्भसोऽब्धीन् कुर्वद्भिर्दृश्यमाना नगनगर नगा भोग पृथ्वी च पृथ्वी पद्मिन्युच्छ्वास्य तेजैरुषसि जगदपि ध्वंसयित्वा तमिस्राम् उस्रा विस्रंसयन्तु द्रुतमनभिमतम् ते सहस्रत्विषो वः अस्तव्यस्तत्त्वशून्यो निजरुचिरनिशानश्वरः कर्तुमीशः विश्वम् वेश्मेव दीपः प्रतिहततिमिरम् यः प्रदेशस्थितोऽपि दिक्कालापेक्षयासौ त्रिभुवनमटतस्तिग्मभानोर्नवाख्या यातः शातक्रतव्याम् दिशि दिशतु शिवम् सोर्चिषामुद्गमो वः मागान्लानि मृणाळी मृदुरिति दयये वा प्रविष्टो हि लोकम् लोकालोकस्य पार्श्वम् प्रतपति न परम् यस्तदाख्यार्थमेव ऊर्ध्वम् ब्रह्माण्डखण्डस्फुटन भयपरित्यक्तदैर्घ्योद्युसीम्नि स्वेच्छावश्यावकाशावधिरवतु सवस्तापनो रोचिरोगः अश्यामः काल एको न भवति भुवनान्तोऽपि वीतेऽर्धकारे सद्यः प्रालेयपादो न विलयमचलश्चन्द्रमा अप्युपैति बन्धः सिद्धाञ्जलीनाम् न हि कुमुदवनस्यापि यद्रोज्जिघाने तत्प्रातः प्रेक्षणीयम् दिशतु दिनपतेर्धाम कामाधिकम् वः यत्कान्तिम् पङ्कजानाम् न हरति कुरुते प्रत्युदाधिक्यरम्याम् नो धत्ते तारकाभाम् तिरयति नितरामाशु यन्नित्यमेव कर्तुम् नालम् निमेषम् दिवसमपि परम् यत्तदेकम् त्रिलोक्याः चक्षुः सामान्यचक्षुर्विसदृशमघभिद्भास्वतस्तान्महो वः क्ष्माम् क्षेपीयः क्षपाम्भः शिशिरतरजलस्पर्शतर्षा धृतेव द्रागाशानेतुमाशाद्विरदकरसरः पुष्कराणीव बोधम् प्रातः प्रोल्लङ्घ्य विष्णोः पदमपि घृणये वादिवेगाद्दवीयः उद्दामद्योतमाना दहतु दिनपतेर्दुर्निमित्तम् द्युतिर्वः नो कल्पापाय वायोरदययदयक्ष्माधरस्यापि गम्या गाढोदीर्णोज्ज्वल श्रीरहणिनरहिता नोतमः कज्जलेन प्राप्तोत्पत्तिः पतङ्गान्न पुनरुपगता मोषमुष्णत्विषो वः वर्तिः सैवान्यरूपा सुखयतु निखिलद्वीपदीपस्य दीप्तिः निःशेषाशावपूरप्रवण गुरुगुणश्लाघनीय स्वरूपा पर्याप्तम् नोदयादौ दिनगमसमयोपप्लवेऽप्युन्नतैव अत्यन्तम् ज्ञानभिज्ञा क्षणमपि तमसा साकमेकत्र वस्तुम् ब्रध्नस्येद्धारुचिर्वो रुचिरिव रुचितस्याप्तये वस्तु नोऽस्तु बिभ्राणः शक्तिमाशु प्रशमित बलवत्तारकौर्जित्य गुर्वीम् कुर्वाणो लीलयाधः शिखिनमपि लसच्चन्द्रकान्तावभासम् आदध्यादन्धकारे रतिमतिशयिनीमावहन् वीक्षणानाम् बालो लक्ष्मीमपारामपर इव गुहो हर्पते रातपो वः ज्योत्स्नाम् शाकर्षपाण्डुद्युदितिमिरमशीशेषकल्माशमीषत् जृम्भोद्भूतेन पिङ्गम् सरसिजरजसा सन्ध्यया शोनशोचिः प्रातः प्रारम्भकाले सकलमपि जगच्चित्रमुन्मीलयन्ती कान्तिस्तीक्ष्णत्विशोक्ष्णाम् मुदमुपनयतात्तूलिके वातुलाम्बः आयान्ती किम् सुमेरोः सरणिररुणिता पाद्मरागैः परागैः आहोस्वित् स्वस्य माहारजन विरचिता वैजयन्ती रथस्य माञ्जिष्ठी पृष्ठवाहा बलिविधुतशिरश्चामरालीनुलोकैः आशङ्क्यालोकितैवम् सवितुरननुते सात्प्रभातः प्रभावः ध्वान्तध्वंसम् विधत्ते न तपति रुचिमन्नातिरूपम् व्यनक्ति न्यक्त्वम् नीत्वा विनक्तम् न वितरतितराम् तावदन्नस्तिशम् यः सप्राधर्मा विरंसीदसकलपटिमा पूरयन् युष्मदाशाम् आशाकाशावकाशावतरण तरुण प्रक्रमोऽर्क प्रकाशः तीव्रम् निर्वाणहेतुर्यदपि च विपुलम् यत्प्रकर्षेण चानु प्रत्यक्षम् यत्परोक्षम् यदिह यदपरम् नश्वरम् शाश्वतम् च यत्सर्वस्य प्रसिद्धम् जगति कतिपये योगिनो यद्विदन्ति ज्योतिस्तद्विप्रकारम् सवितुरवतु वो बाह्यमाभ्यन्तरम् च रत्नानाम् मण्डनाय प्रभवति नियतोद्देशलब्धावकाशम् वह्नेर्दार्वादिदग्धुम् निजजडिमतया कर्तुमानन्दमिन्दोः
यच्च त्रैलोक्यभूषा विधिरघदघनम् कालिवृष्ट्याशु तद्वः बाहुल्योत्पाद्यकार्याधिकतरमवतारेकमेवार्कतेजः मीलच्चक्षुर्विजिह्मश्रुतिजठरसनम् निर्भीतघ्राणवृत्तिः स्वव्यापाराक्षमत्वक्परिमुषितमनश्वासमात्रावशेषम् दिश्रस्ताङ्गम् पतित्वा स्वपदपहरतादश्रियम् वोर्कजन्मा कालव्यालापलीढम् जगदगद इवोत्थापयन् प्राक्प्रतापः निःशेषम् नैषमम्भप्रसभमवनुदन्नश्रुलेशानुकारी स्तोकस्तोकापनीतारुणरुचिरचिरादस्तदोषानुषङ्गः दाता दृष्टिम् प्रसन्नाम् त्रिभुवननयनस्याशु युष्मद्विरुद्धम् बध्याद्ब्रध्नस्य सिद्धाञ्जनविधिरपरः प्राक्तनोर्चिः प्रचारः भूत्वा जम्भस्य भेत्तुः कगुभिपरिभवारम्भभूः शुभ्रभानोः बिभ्राणा बभ्रुभावम् प्रसभमभिनवाम् भोजजृम्भा प्रगल्भा भूषा भूयिष्ठशोभा त्रिभुवनभवनस्यास्य वैभाकरी प्राक् विभ्रान्तिभ्राजमाना विभवतु विभवोद्भूतये सा विभावः संसक्तम् सिक्तमूलादभिनवभुवनोद्यानकौतूहलिन्या यामिन्या कन्ययेवामृतकरकलशावर्जितेनामृतेन अर्कालोकः क्रियाद्वो मुदमुदय शिरश्चक्रबालालबाला उद्यन्बालप्रबालप्रतिमरुचिरः पादपप्राक्प्ररोहः भिन्नम् भासारुणस्य क्वचिदभिनवया विद्रुमाणाम् द्विषेव त्वङ्गन्नक्षत्ररत्नद्युतिनिकरकरालान्तराळम् क्वचिच्च नान्तर्निःशेषकृष्णश्रियमुदधिमिवध्वान्तराशिम् पिबंस्तात् और्वः पूर्वोऽप्यपूर्वोऽग्निरिव भवदघः पृष्टयेर्तावभासः गन्धर्वैर्गद्यपद्यव्यधिकरितवचो गृह्यमातोऽद्यवाद्यैः आद्यैर्यो नारदाद्यैर्मुनिभिरभिनुतो वेदवेद्यैर्विभिद्य आसाद्यापद्यतेयम् पुनरपि च जगद्यौवनम् सद्य उद्यन् उद्योतोद्योतितद्यौर्यदुदिवसकृतो सावपद्यानिवोद्य आवानैश्चन्द्रकान्तैश्च्युततिविरतया दानवात्तारकानाम् येनाङ्गालोकलोपादुपहतमगसामोषधीनाम् लयेन आरादुत्प्रेक्ष्यमाणा क्षणमुदयतडान्तर्हितस्याहिमांशोः आभाप्राभादिकीवो वतुनतु नितराम् तावदाविर्भवन्ति सानौ सानोदयेनारुणितदल पुनर्यौवनानाम् वनानाम् आलीमालीढपूर्वा परिहृतकुहरोपान्तनिम्ना तनिम्ना भावो भावोपशान्तिम् दिशतु दिनपतेर्भासमाना समाना राजी राजीवरेणोः समसमयमुदेति वयस्या वयस्या उज्जृम्भाम्भोरुहाणा प्रभवति पयसाम् याश्रियेणोष्णतायै उष्णात्यालोकमात्रम् न तु दिशति दृशाम् दृश्यमाना विघातम् पूर्वाद्रेरेव पूर्वम् दिवमनुच पुनः पावनी दिङ्मुखानाम् येनाम् सेनी विभासौ नुदतु नुदिपदैकास्पदम् प्राक्तनीवः वाचाम् वाचस्पतेरप्यचलभिदुचिताचार्यकानाम् प्रपञ्चैः वैरञ्जानाम् तथोच्चारितचतुररुचाम् चाननानाम् चतुर्णाम् उच्येतार्चासु वाच्यच्युतिशुचिचरितम् यस्य नोच्चैर्विविच्य प्राच्यम् वर्चश्चकासच्चिरमुपचिनुता तस्य चण्डार्चिशोभः मूर्धन्यद्रेर्धातुरागस्तरुषिकिसलयो विद्रुमौघः समुद्रे दिङ्मादङ्गोत्तमाङ्गेष्वभिनवनिरितः सान्द्रसिन्दूररेणुः सीव्निव्योम्नश्च हेम्नः सुरशिखरिभुवो जायते यः प्रकाशः शोणिम्नासौ खरांशो रुषसि दिशतु वः शर्म शोभैकदेशः अस्ताद्रीशोत्तमाङ्गे श्रितशशिनितमः कालकूटे निपीते याति व्यक्तिम् पुरस्तादरुणकिसलये प्रत्युषः पारिजाते उद्यन्त्या रक्तपीताम्बरविशदतरोद्वीक्षिता तीक्ष्णभानोः लक्ष्मीर्लक्ष्मीरिवास्तु स्फुटकमलपुटापाश्रया श्रेयसेवः नोदन्वान् जन्मभूमिर्न तदुदरभुवो बान्धवाः कौस्तुभाद्याः यस्याः पद्मम् न पाणौ न च नरकरिपूरस्थली वासवेश्म तेजो रूपा परैव त्रिषु भुवनतलेष्वादधाना व्यवस्था सा श्रीश्रेयांसि दिश्यादशिशिरमहसो मण्डलाग्रोद्गता